श्री विष्णु सहस्त्रनाम स्तोत्रम। भीष्म पितामह ने अपनी मृत्यु शैया पर युधिष्ठिर को भगवान विष्णु के 1000 नामों से युक्त इस कल्याणकारी स्तोत्र का उपदेश किया था। विष्णु सहस्त्रनाम स्तोत्र का पाठ बहुत लाभप्रद एवं कल्याणकारी है एवं सभी इच्छाओं को पूरी करने में समर्थ है। यदि आपकी कोई विशेष इच्छा है जो आसानी से पूर्ण नहीं हो पा रही है तो भी एक मार्ग है। गुरुवार के दिन से विष्णु सहस्त्र नाम के पाठ का अनुष्ठान आरंभ करें। विशेष इच्छा पूर्ति के लिए स्नान के बाद पीले वस्त्र धारण करें। पूजा स्थान पर जल से भरा हुआ कलश रखें। जल कलश के बिना ये पाठ अधूरा माना जाता है। कलश पर आम के पत्ते और नारियल रखकर पाठ की शुरुआत करें। विष्णु सहस्त्र नाम के 51 पाठ लगातार 21 दिनों तक करें और पाठ समाप्त होने पर भगवान विष्णु को लगाया पीला भोग स्वयं ग्रहण करें। श्री हरि अथ श्री विष्णु सहस्त्र नाम स्तोत्रम्। यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे। नमः समस्त भूतानां आदिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभु विष्णवे। वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः सान्त्वनं पुनरेवाभ्यभाषत। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः सान्त्वनं पुनरेवाभ्यभाषत। युधिष्ठिरोवाच किमेकं देवतं लोके किं वाप्यकं परायणं हस्तवन्तः कं कमर्चन्तः प्राप्नुर्यर्माणमासीत्। को धर्मः सर्वधर्माणां भवता परमो मतः किं जपन्मुच्यन्ते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेशेण पुरुषशतोत्थितः। तमेव चार्च्य नित्यं भक्त्या पुरुषमव्ययं ध्यानस्तुवन्नाम्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् स्तुवन्नित्यं सर्वदुःखार्तिको भवेत्। ब्राह्मण्यं शर्मधर्मज्ञं लोकानां कीर्तिवर्धनं लोकानाथं महद्भूतं सर्वभूतभावोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्थवैर्चरन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणः। पवित्राणां पवित्रं यो मंगलानां च मंगलं देवतं देवतानां च भूतानां यो अव्ययः पिता। यतः सर्वाणि भूतानि भवन्ति युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षयम्। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुनाम सहस्रमे शृणुपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषभपरिगीतानि तानि वक्ष्यामि भूतये। ओम विष्णु विष्णु वषट्कारो भूतभव्य भवत् प्रभु भूतकृद भूतभृद भाव भूतात्मा भूत भावना। भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योग विदां नेता प्रधान पुरुषेश्वरः नारसिंह वपु श्रीमान् केशवः पुरुषोत्तमः। शर्वः शर्वः शिवः अष्टारो भूतादिनिरव्यये संभवो भावनो भर्ता प्रभो प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महाश्वनः अनादिनिधनो धाता विधाता धारोत्तमः। अप्रमेयो ह्रीकेशः पद्मनाभो अमरप्रभु विश्वकर्मा मनुष्यत्वष्टा अस्तविष्ठ अस्थावृयधुरो। अग्रः शाश्वतः कृष्णो
लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिकुब्धां पवित्रं मङ्गलं परम्। ईशानः प्राणिदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहं शमश्चरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरो सिद्धः सिद्धि सर्वादिरुच्यते वृषाकपिर्मे आत्मा शर्वयोग विनश्यतः। वशुर्षुम्ना सत्यः शमात्मा शमितः शमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिश्रवा अमृतः शाश्वतः अस्थूलारो वरारोहो महातपः सर्वगः सर्वविद्या भानु विश्वकसेन जनार्दनः। वेदो वेदविद्यङ्गो वेदांगो वेदविद् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतः कृतः चतुरात्मा चतुर्भुजः चतुर्दष्ट चतुर्भुजः शरुर्भोजनं भोक्ता सहित जगजादिजः अनघो विजयो जेताः विश्वयोनि पुनर्वसुः। उपेन्द्रो वामन प्रांशुर्मोघः सुरुर्जितः अतीन्द्रियः संग्रहो सर्गो धृतात्मा नियमो यमः। वेदो वेदः सदा योगी विरहामाधवो मधु अतीन्द्रिय महामायो महाउत्सो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुती अनिर्देश्यो वपु श्रीमान् मे आत्मा महादृढृकः। महिश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धो सुरानन्दो गोविन्दो गोविन्दामपतिः। मरीचिर्दमनो हंसः शूर्पणो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृतः सदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो धर्मशः शास्ताः विश्वस्तात्मा सुरारिः। गुरुर्गुरुर्तमो धामः सत्य पराक्रमः निमिषो अनिमिषः शृङ्गी वाचस्पतिर्धारदी अग्रणिर्ग्रामीणः श्रीमान्ययो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षर सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संवर्धनः अहं समर्थको बृहन्प्रणिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदिग्विषो भुग्भिः शतकर्ता शतकृतः साधुर्यो नारायणो नरः असंख्येयो प्रमेय आत्मा विशिष्ट सृष्टकृच्छ्ची सिद्धार्थ सिद्धसंकल्पः सिद्धद सिद्धिसाधनः वृषाहि विश्वो विष्णुर्विशुप्रवाह विशोदरः वर्धनो वर्धमानश्च विभक्तश्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः सिपिविष्ठः प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्तर्श्चन्द्रासुभास्करः धृति अमृताशुद्भवो भानु चतुर्विन्दो सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पवनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिधुगावर्तो नैकमायो महासनः अदृश्यो अव्यक्तरूपश्च सहस्रजिदनन्त्यतिजितः इष्टो अविष्टः शिष्टिष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ताः विश्वबाहुर्महीधरः अच्युतः प्रथिनः प्राणः प्राणदो वासवानुजः अपामनिद्रदधिष्ठानं प्रमत्तः प्रतिष्ठितः अस्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः
वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारण अस्तारः सुरः सौरिजनेश्वरः अनुकूलः सतावर्तः पद्मे पद्मनिभीक्षणः पद्मनाभो अविर्निन्दाक्षः पद्मं गर्भः सरीवृतः महरिद्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्वो भीमः शमयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवासिमितञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरहशः महीधरो महाभागो वेगवान्मिताशनः उद्भवो क्षोभणो देवः श्रीगर्वः परमेश्वरो करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परिरुद्ध परम् अस्पष्टतुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजामार्गो नयो अनयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरुधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार अस्थावर अस्थाणु प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्ण अस्थाविष्ठो अभुधर्मो युको महामखः नक्षत्रः नेमिर्नक्षत्री क्षमः क्षामः समिहनः यज्ञयुज्यो महायजश्च क्रतुः सत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वेभ्यो ज्ञानमुत्तमम् सुकृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वाप्नः स्वयशो व्यापी नैकात्मा नैककरं कृतः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्ध धर्मक्रुद्ध धर्मी शतसप्तक्षरं क्षरम् अविख्याता सहस्रांशो विधाता कृतलक्षणः गभस्तनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवशो देववृदुन्दरः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतवृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको अमृततपः सोमः पूर्जितपुरुषोत्तमः विनियोजय सत्यसन्धो दाशरः सत्यतां पतिः जीयो विनेता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरन् अनन्तात्मा महदोदधिशयन्तकः अजो महः स्वाभाव्यो जीतामृतः जीतः मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मः त्रिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गकृतान्तकृतः महावराहो गोविन्दः सुशीर्णः कनकाङ्गदी गुहो गभीरो गहनः गुप्तश्चक्रगदाधरः वेधास्वाङ्गो अजितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् महाहन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिशक्तमः सुधन्वा खण्डर सुरदारुडो द्रविडः प्रदः दिविस्पृक्ष सर्वदृग्यासो वाचस्पतिर्नियो निजः त्रिशामः सामगः शामः निर्वाणं भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् सुभङ्ग शान्तिदः स्रष्टा कुमुदः कुलेशवः गोवितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा
संक्षिप्ता क्षेम कृच्छवी श्रीवत्सा वक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभवानः श्रीधर श्रीकरः श्रेयः श्रीमालोत्रया आश्रयः स्वच्छः सङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विद्यात्मा सत्कीर्तिश्चिन् संशयः उद्दीर्णः समर्थश्च छुर्निशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अतिप्रमितरथः प्रद्युम्नो अमितविक्रमः कालनेमिः विरहः शौरी सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णु वीरो अनन्तधनञ्जयः ब्राह्मण्यो ब्रह्माकृद ब्रह्मा ब्रह्मविवर्धनः ब्रह्माविद् ब्राह्मणो ब्रह्मी ब्राह्मयज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवी अस्तव्य अस्तप्रिया श्रोत्रम् अस्तुति सोततारणप्रिया पुण्यप्रियता पुण्यः पुण्यकीर्तिर्गणामयः मनोजवस्तीर्थकरो वशुरेता वशुप्रदो वसुदेवो वशुरशोमना हव्य शतगति शतकृतिः सत्ता शतभूति शतपरायणः सुरसेनो यदुश्रेष्ठः सन्निवास सुयामुनः भूतवासो वसुदेवो सर्वासुनयोनलः दर्पः दर्पदो दृप्तो दुर्धरो अथा पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति मूर्तिमानः अनेकमूर्तिरव्यक्तः शतमूर्ति सतातनः एकोनेकः सवहकः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथयो माधवो भक्तवत्सलः सुवर्णो वडो हेमाङ्गो वराङ्गश्च नन्दाङ्गदी विरहा विषमः शून्यो घृताशिरश्चलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमिदामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धुतिधरः सर्वशस्त्रभृतामवरः प्रग्रहो निग्रहो व्यग्रहो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्विभुश्चतुर्गतिः चतुरात्मा चतुर्बाहो चतुर्वेदविदेके पा समवर्तो निवृत्तात्मा दुर्जयो दुर्वित्कमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकशारङ्गः सुतवन्तु अस्तवन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुर्छोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यपाविनो अनिलः अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजितत्रापनः न्याग्रो दुदा अम्बरो अस्वस्थश्चारुरान्द्रिनिषूदनः सुलभः सुव्रतः सिद्धः शत्रुजितत्रापनः न्याग्रो दुदु अम्बरो अस्वस्थश्चारुरान्द्रिनिषूदनः सहस्रार्ची सप्तजिः सप्तदा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भरकृद्भयनाशनः अनुबृहत्कृशः स्थूलो गुडभृन्यगुर्निर्गुडो महान् अधृतः स्वाश्चः प्राङ्गशो वंशवर्धनः भारभृतकथितो योगी योगिशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः
भारवृत कथितो योगी योगीश सर्वकामदः धनुर्धरो धनुर्वेदो दण्डोदमितादमः अपराजितः सर्वशः नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यधर्मपरायणः अभिप्रायप्रियाहारो प्रियकृतकृतिवर्धनः विहायशगतिर्ज्योतिः सुरुचिहृतभुग्यभू रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तभूतबुद्भोक्ता शुकदोऽनेकजोऽग्रजः अनिवर्णसदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलकविरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्तिदक्षिणः अरौद्रः कुण्डलीचक्री विक्रम्योर्जितशासनः सत्तादिगसप्तशः शिशिरः सर्वऋकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिडामवरः विदत्तमोवितभय पुण्यशवनकीर्तनः उत्तरो दुष्कृतिः पुण्योदुष्वपननाशनः विरहारक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्री अर्जितमन्युभयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारानिलो धाताः पुष्पः स प्रजागरः ऊर्ध्वगः सप्ताथाचरः प्राणदः प्राणवः पणः प्रमाणं प्राणनिलयः प्राणवृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममित्यजरातिगः भूर्भुवस्तारुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्ध यज्ञकृतज्ञ यज्ञभुज्ञ यज्ञसाधनः यज्ञान्त यज्ञकृतगुहा मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टाः क्षितिसः पापनाशनः शङ्खवृणं नन्दकी चक्रे सारं धन्वा गदाधरः रथाङ्गपाणिर्क्षोभ्यः सर्वप्रहरणायुधः ओमिति। इतिदं कीर्तनस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितम्। ये इदमं शृणु नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चितो अश्मुत्रे च मानवः। वेदान्तो ब्राह्मणः स क्षत्रियो विजयः भवेत् वैश्यो धनसमृद्धः स क्षुद्रसुखमाप्नुयात्। धर्मार्थे प्राप्नुयात् धर्मार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थे प्राप्नुयात् प्रजा। भक्तिमान्य सदसत्थाय शुचिदस्तमानसः सहस्रं वसुदेवस्य नाम्नामेत परिकीर्तयेत्। एषः प्राप्तो विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नुयात्येनमुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विदन्ति भवत्यरोगो धृतिमाम्बल रूपगुणवान्वितः। रोगार्तो मुच्यते रोगान् बद्धो मुच्यते बन्धनात् भयान्मुच्यते वितस्तु मुच्यतत्तापन आपदः। दुर्गाण्यतिदारत्याशो पुरुषः पुरुषोत्तमम् अस्त्वनां सहस्रेशे नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मा सनातनः। न वासुदेव भक्तानां शुभं विदते क्वचित् जन्ममृत्युजराव्याधि भयं नैव पजायते। इमम् अस्तवं धियानं श्रद्धाभक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीदिति स्मृतिकृतिभिः। न क्रोधो न च मात्स्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। धवसरचन्द्राकनक्षत्रा खं दिशो गुरुमोहोदति वसुदेवस्य वीर्येण धृतानि
महात्मना ससुरासुर गंधर्वं सयछोर राक्षसं जगदेशे वर्ततेदं कृष्णस्य सचराचरम् इंद्रियाणि मनोबुद्धि सत्वं तेजो बलं धृति वासुदेवात्मा कान्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वगमानामाचरः परत्वं परिकल्पते आचार प्रभो धर्मस्य प्रभुरुच्यते श्रेय पितरो देवा महाभूतानि धातवः जगं जंगम चेदं जगन्नारायणो भवत् योगो ज्ञानं च सांख्यं विद्या शिल्पादि कर्म च वेदा शस्त्राणि विज्ञानमेत सर्वं जनार्दनात् एको विष्णु महद्भूतं पृथग्भूतान्यकशः त्रिलोकान्नाव्ययप्य भूतात्मा भुङ्गते विश्वभुग्गवे इमम् अस्त्वं भगतो विष्णुर्व्यासेन कीर्तितं पठेत् इच्छेत् पुरुषः श्रेयं प्राप्नोति सुखानि च विश्वरेश्वरमजं देवं जगतप्रभाव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराम् इति विष्णुसहस्रनाम सम्पूर्णम्।